ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಪ್ರೀತಿಯೋಗದ ಸೋಮವಾರವಿದು. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀ ಶಿವದೇವರ ಶಕ್ತಿಶಾಲಿ ಈಶಾನ ಸ್ತುತಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಮಹಾಭಾರತದ ದ್ರೋಣ ಪರ್ವದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ವ್ಯಾಸ ಮಹರ್ಷಿಗಳು ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಯಾವ ಫಲ ಬೇಕೋ ಆ ಫಲ ದೊರೆಯುತ್ತದೆ. ಮನೆ ಮಂದಿಯ ಮಧ್ಯೆ ಪ್ರೀತಿ ಹೆಚ್ಚಾಗುತ್ತದೆ, ಕಷ್ಟಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಜೀವನವಿಡೀ ಅನ್ನದ ಕೊರತೆ ಬರುವುದಿಲ್ಲ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಅಂಗಾಲು ಒಡೆದಿರುವವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಅರ್ಧ ಚಮಚ ಹರಳೆಣ್ಣೆಗೆ ಅರ್ಧ ಚಮಚ ಕಹಿಬೇವಿನ ಎಣ್ಣೆಯನ್ನು ಹಾಕಿ, ನಂತರ ಇದಕ್ಕೆ ಕಾಲು ಚಮಚ ಅರಶಿನವನ್ನು ಹಾಕಿ ಈ ಮಿಶ್ರಣವನ್ನು ಒಡೆದಿರುವ ಜಾಗಕ್ಕೆ ಹಚ್ಚಿ. ಈ ರೀತಿ ಮಾಡುವುದರಿಂದ ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಈಶಾನಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಮಹಾದೇವಂ ಹರಂ ಸ್ಥಾಣುಂ ವರದಂ ಭುವನೇಶ್ವರಂ ಜಗತ್ಪ್ರಧಾನಮಧಿಕಂ ಜಗತ್ಪ್ರೀತಮಧೀಶ್ವರಂ. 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 ಮಹಾದೇವಂ ಹರಂ ಸ್ಥಾಣುಂ ವರದಂ ಭುವನೇಶ್ವರಂ. जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम्। महादेवं हरं स्थाणुं वरदं भुवनेश्वरं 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 जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम्। महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् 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 जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम्। महादेवं हरं स्थाणुं वरदं भुवनेश्वरम्। जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम्। महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् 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 जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम्। महादेवं हरं स्थाणुं वरदं भुवनेश्वरम्। जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम्। महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम्। महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम्।